శ్రీమాత్రే నమ సౌంద్రలహరిలోని తొంభై తొమ్మిది శ్లోకం చదువుతున్నాను వినండి సరస్వత్యా స పిహరే రీవ్రత శిథిలయతి వుషా చిరంజీవేవాపిత పశు పాశ వ్యతికర పరానందాభిం रसयती रजनवान्स्वत लक्ष्म्या विधि हसत्नों विहरते सरस्वत्या लक्ष्म्या विधि विहरते सरस्वत्या लक्ष्म्या विधि विहरते।, विहरते सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रथे पातिव्रत्यं शिथिलयति रम्येन वपुषा रथे पातिव्रत्यं शिथिलयति रम्येन वपुषा रथे पातिव्रत्यं शिथिलयति रम्येन वपुषा रथि पातिव्रत्यं शिथिलयति रम्येन वपुषा

िक्यं रसयति रसं पद्भजनवान् पर रसयति रसं पद्भजनवान् पर रसयति रसं पद्भजनवान् पर रसयति रसं पद्भजनवान् सरस्वत्या लक्ष्म्या विधि हरीस विहरते रति पातिव्रत्यं शिथिलयतिरम मेधवपुषा चिरंजीवन्नेवा जपित पशुप पाशव्यतिकरह परानंदाभिक्यं रसयति रसं पद्म